अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। झारखण्ड राज्यस्य विधानसभा निर्वाचनम् आलक्ष्य प्रथमचरणगतेभ्यः 43 आसनेभ्यः अद्य प्रभृति आरभते नामाङ्कन प्रक्रिया। घटकदलानां मध्ये आसनसङ्ख्यादिविषये जायेत तत्र चर्चा। शपथग्रहणात् परं हरियाणा राज्ये मन्त्रिमण्डलीयं प्रथमं समुपवेशनमद्य। विविधमन्त्रालयानुगुणं मन्त्रिमण्डलीयावण्टनं भवितुमर्हम् अद्य। बहराइच हिंसा प्रकरणे उत्तरप्रदेशारक्षिबलेन विहितं त्वरितं कार्याचरणं। 5 आरोपिणः जाताः निगडिताः। शुक्रवासरीयात् नमाज इत्येतस्मात् पूर्वं तत्र नियोजिता अस्ति सुदृढा सुरक्षा। अथ क्रीडावार्तासु बेंगलुरु निकषस्पर्धायां न्यूजीलैंड दलं 34 धावनाङ्कानां भजते अग्रत्वं। द्वितीयदिवसावसानसमयं यावत् न्यूजीलैंड दलेन अर्जिताः सन्ति स्तोभत्रयहानि पुरस्सरम् 80 धावनाङ्काः। भारतेन स्वप्रथमपाल्यां केवलाः 46 धावनाङ्काः एव अर्जिताः। साम्प्रतं वार्ताः विस्तृतीकृताः। नायब सिंह सैनी इत्यसौ अनारतं द्वितीयवारं हरियाणा राज्यस्य मुख्यमन्त्री जातः अस्ति। पंचकूला इत्येतस्य दशहरा प्राङ्गणे आयोजिते भव्ये समारोहे राज्यपालः बण्डारू दत्तात्रेयः तस्मै पदस्य तद्गोपनीयतायाः च शपथं दापितवान्। नायब सिंह सैनी इत्येतेन सह 13 मन्त्रिणः अपि सम्बद्धानां पदानां शपथं गृहीतवन्तः। मन्त्रिपदार्थं शपथग्रहीतारः अनिल विजः, कृष्ण पवारः, विपुल गोयलः, डॉक्टर अरविंद शर्मा, श्रुति चौधरी, आरती रावः, गौरव गौतमः, राजेश नागरः इत्यादयः आसन्। प्रधानमंत्री नरेंद्र मोदी, केंद्रीय मंत्रिणः राजनाथ सिंहः, अमित शाहः, मनोहर लाल खट्टरः अथ अन्ये अनेके भाजपा इत्येतस्य दलस्य नेतारः शपथग्रहण समारोहे प्रतिभागं विहितवन्तः। एतान् हि सर्वान् अतिरिच्य अनेकेषां राज्यानां मुख्यमन्त्रिणः, दलस्य वरिष्ठनेतारः च एतस्मिन् शपथग्रहण समारोहे उपस्थिताः आसन्। हरियाणा मन्त्रिमण्डलस्य संघटनानन्तरं हरियाणा मन्त्रिमण्डलस्य प्रथमा मन्त्रणा अद्य समायोजिता स्यात्। मुख्यमन्त्रिणः नायब सैनी इत्येतस्य अध्यक्षतायां समायोज्यमाने एतस्मिन् उपवेशने सर्वे अपि 13 मन्त्रिणः सम्मिलिताः भवेयुः। सूचनानुसारम् उपवेशनात् प्राक् नवमन्त्रिणां विभागानाम् आवण्टनमपि जायेत। सममेव विधानसभायाः सत्रम् अथ विधानसभायाः अस्थायित्वेन अध्यक्षस्य नामनिर्णयः अपि भवितुं शक्नोति। एतस्मिन् हरियाणा राज्यस्य संसदः सत्रे विधानसभायाः समे अपि 9 सदस्याः प्रतिज्ञापयिष्यन्ते इति ध्यानास्पदम् अस्ति। झारखण्ड विधानसभा निर्वाचनस्य प्रथमचरणार्थम् अद्य नामाङ्कन प्रक्रिया समारब्धा स्यात्। मुख्यः निर्वाचनायुक्तः राजीव कुमारः प्रतिपादितवान् यत् प्रत्याशिनः अन्तर्जालमाध्यमेन अपि नामाङ्कनं कर्तुं शक्नुवन्ति। एतस्मिन् क्रमे झारखण्ड विधानसभा निर्वाचनम् उद्दिश्य भाजपा इति दलं निजप्रत्याशिनां प्रथमां सूचीं प्रकाशयेत् इति सम्भाव्यते। अवधेयास्पदम् एतत् यत् झारखण्ड विधानसभा निर्वाचनस्य प्रथमे चरणे 43 विधानसभासनेभ्यः नवम्बर मासस्य 13 दिनाङ्के मतदानम् अनुष्ठास्यते। प्रधानमंत्री नरेंद्र मोदी ह्यः अन्ताराष्ट्रियस्य अभिधम्म इत्येतस्य अर्थात् अभिधर्मदिवसस्य अथ च पालिभाषायाः शास्त्रीयभाषात्वेन श्रेणीप्रदानपरस्य समारोहस्य अनुषङ्गेण सम्बोधनं विहितवान्। नवदिल्ल्याः विज्ञानभवने आयोजिते एतस्मिन् समारोहे 14 देशेभ्यः आगताः शिक्षाविदः, भिक्षवः, बौद्धधर्मस्य युवानः, विशेषज्ञाः च बहुसङ्ख्यायां भागं गृहीतवन्तः। विशिष्टं हि एतद् आयोजनं भारतप्रशासनेन अन्ताराष्ट्रियबौद्धपरिसङ्घेन च कृतम्। प्रधानमंत्री नरेंद्र मोदी स्वीय संबोधने तावत् विश्वशान्त्यै किं वा विश्वकल्याणाय भगवतः बुद्धस्य सन्देशान् स्मृतवान्। वैश्विकसङ्घर्षविषयम् उद्धृत्य असौ विश्वं न्यवेदयत् यद् न हि युद्धे प्रत्युत बुद्धे एव समाधानं प्राप्येत इति।
प्रधानमंत्री समृद्ध भारतीय रिक्तजातस्य निरन्तरम् उपेक्षां विनिर्दिश्य उक्तवान् यत् भारतं साम्प्रतं नूतननिर्माणसहितं स्वीयमतीतमपि रक्षति इति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः दिवसद्वयीय यात्रार्थम् अफ्रीका महाद्वीपस्य मलावी देशं प्राप्तवती। असौ भारत मलावी वाणिज्यपरं समुपवेशनं सम्बोधितवती। तया उक्तं यत् द्वयोः देशयोः सम्बन्धः अतीव प्राक्तनः, अथ सम्प्रति अपि भारतेन मलावी देशे $50 कोटि सम्मितमूल्यतः अपि अधिकनिवेशः कृतः अस्ति इति। उच्चतमन्यायालयस्य संविधानपीठेन नागरिकताविधेः धारा 6A इत्येतस्याः संवैधानिकवैधता विषये निर्णयः श्रावितः। 5 न्यायाधीशानां पीठेन एतस्मिन् विषये बहुमतेन निर्णयः प्रदत्तः यद् एषा धारा वैधत्वम् आवहति इति। अर्थात् 55-अधिक-19-शततमवर्षस्य नागरिकताधिनियमस्य धारायाः 6A इत्येतस्याः संवैधानिकवैधता सुरक्षिता स्थास्यति। एतदन्तर्गतं 66-अधिक-19-शततमवर्षस्य जनवरी मासस्य प्रथमदिनाङ्कात् पूर्वम् असमराज्ये प्रविष्टेभ्यः अप्रवासिभ्यः अपि नागरिकता प्रदत्ता अस्ति। केन्द्रीय स्वास्थ्य राज्य मंत्री पदासीना अनुप्रिया पटेल उक्तवती यत् भारतेन औषधीनां सूच्यौषधीनां चिकित्सोपकरणानाम् उत्पादन सम्बद्धाः विश्वस्तरीयाः नियमाः निर्मिताः, येन सुरक्षित गुणवत्तापूर्णानाम् औषधीनां सूच्यौषधीनां चिकित्सोपकरणानां निर्माणं भवति। औषधनियामकप्राधिकरणानाम् 19 अन्ताराष्ट्रियसम्मेलनस्य सम्बोधनक्रमे अनुप्रिया पटेल उक्तवती यत् नवीनौषध नैदानिकपरीक्षण नियम चिकित्सोपकरण नियमैः देशे वैज्ञानिकं नैतिकं च संशोधनं प्रवर्धितमस्ति इति। गतदिने महर्षि वाल्मीकि जयन्त्यवसरे अयोध्यावासिनः कोविदार वृक्षस्य पत्रेषु श्रीरामनाम लिखित्वा पूजां विहितवन्तः। भवद्भिः ज्ञेयं यत् रामायणग्रन्थे अथ हरिवंशपुराणे अपि कोविदार वृक्षस्य वर्णनमाप्यते। एतदनु वाल्मीकिरामायणग्रन्थे उल्लेखः अस्ति यत् यदा भरतः चित्रकूटस्थलम् उपेत्य श्रीरामम् अयोध्यानगरे प्रत्यागमनार्थं प्रार्थितवान् तदा तदीयरथे कोविदार वृक्षस्य ध्वजः स्थापितः आसीत्। मन्दिरपूजकः प्रतिपादितवान् यत् एषः वृक्षः जयस्य शक्तेः च प्रतीकभूतत्वेन अवलोक्यते। उच्चतमन्यायालयस्य मुख्यन्यायाधीशः DY चन्द्रचूडः दिल्ल्याम् आयुर्वेदाय समग्रानुसन्धाने अथ वैश्विकावसरेषु आयोजितम् अन्ताराष्ट्रियसम्मेलनम् उद्घाटितवान्। एतस्मिन् सम्मेलने केन्द्रीयायुषस्वास्थ्यपरिवारकल्याणराज्यमन्त्री प्रतापराव जाधवः अपि उपस्थितः आसीत्। सम्मेलनं सम्बोधयन् मुख्यन्यायाधीशेन उक्तं यत् उत्तमपरिणामकारणात् सम्पूर्णविश्वे आयुर्वेदस्य प्रचलनं वर्धमानमस्ति। सर्वे अपि स्वस्थजीवनशैल्यै आयुर्वेदस्वीकरणविषये वदन्तः भवन्ति। आयुर्वेदस्य विकासाय भारतस्य कार्याणि प्रकाशयन् केन्द्रीयायुष राज्यमन्त्री प्रतापराव जाधवः अवदत् यत् विगत 10 वर्षेषु आयुर्वेदः अभूतपूर्वसमीचीनपरिवर्तनस्य साक्षी अभवत्। केन्द्रप्रशासनस्य नीतीनां कारणात् जनानाम् आयुर्वेदं प्रति रुचिकारणात् अद्यत्वे चिकित्साशास्त्रस्य छात्राः आयुर्वेदाय प्राधान्यं ददति। नवदिल्ली स्थिते इंदिरा गांधी राष्ट्रीय कला केन्द्रे पंडित आत्मा बापू शर्मा इत्येतस्य पूर्वी भारत में एक अगस्त्य इति पुस्तकं विमोचितं गतम्। एतस्य महत्वपूर्णस्य पुस्तकस्य सम्पादनं किच्चिंग ताबम रुखिनी कुमार शर्मा इत्यसौ सुखदेवा शर्मा हंजाबम इत्येषः च कृतवन्तौ। एतस्मिन् कार्यक्रमे भारतस्य संस्कृतिः सभ्यता च इति विषये विद्वद्भिः गहनचर्चा कृता। एतस्मिन् अवसरे उपस्थिताः विद्वांसः शोधार्थिनः च पुस्तकस्य प्रशंसां विहितवन्तः अथ भारतीयसंस्कृतेः सभ्यतायाः च गहनाध्ययनार्थम् अमूल्यं संसाधनत्वेन वर्णितवन्तः। एतस्मिन् विशेषकार्यक्रमे राष्ट्रीय स्वयंसेवक संघस्य डॉक्टर कृष्णगोपालः मुख्यातिथित्वेन उपस्थितः आसीत्।
भारते इस्रायेलदेशस्य राजदूतः रेउवेन् अज़र् इत्यसौ अचिरादेव अयोध्यानगरीस्थस्य श्रीरामजन्मभूमिमन्दिरस्य भ्रमणं कृतवान्। रेउवेन् अज़र् इत्येतेन तत्र स्वपत्न्या सह श्रीरामविग्रहस्य दर्शनमपि विहितम्। श्रीरामविग्रहस्य दर्शनात् परं रेउवेन् अज़र् इत्यसौ अवदत् यत् अयोध्यानगरीं प्रति आगमनम् अभिलक्ष्य नित्यं वर्धमानाः भक्ताः ज्ञापयन्ति यत् भारते एतत् स्थलं कियत् महत्त्वपूर्णमस्ति इति। असौ प्रत्यपादयत् यत् श्रीरामविग्रहम् अवलोक्य नूनं विशेषानुभवः जातः इति। I was really honored to visit this magnificent temple in Ayodhya for the Lord Ram. I was moved to see the number of pilgrims that are coming every day, about 10,000, and this is a testament of the importance of this place for the Hindu faith. As you know, Israel and the people of Israel, like the people of India, are an ancient people. They have an ancient religion and tradition and heritage, and I see that like we are proud of our heritage, you are proud of your heritage as well. This is something very important because devotion gives you strength and conviction, and therefore I was really moved to visit here and to see the devotion of the pilgrims and the worshippers. विश्व स्वास्थ्य संघटन पक्षतः अनतिचिरमेव समुद्घोषितं गतं यत् भारतेन एतस्मिन् वर्षे ट्रैकोमा इत्येतस्य गम्भीरस्य नेत्ररोगस्य निवारणक्रमे ऐतिहासिकी सफलता प्राप्ता अस्ति। दक्षिणपूर्वेशिया क्षेत्रे भारतं तृतीयः देशः संवृत्तः येन एषा स्थितिः समवाप्ता अस्ति। विश्व स्वास्थ्य संघटनेन तावत् नवदिल्ल्यां क्षेत्रीयसमितेः समुपवेशने ट्रैकोमा इत्येतस्मात् रोगात् समुन्मूलनम् अभिलक्ष्य रोगोन्मूलनस्य प्रमाणपत्रं भारताय प्रदत्तम्। ध्यातव्यमस्ति यत् एतस्य रोगप्रसारस्य निवारणाय भारतप्रशासनेन तु 63-19-तमे वर्षे एव राष्ट्रियं ट्रैकोमा इत्येतद् रोगविरुद्धं नियन्त्रणपरम् अभियानं प्रारब्धमासीत्। बेङ्गलूरुनगरे भारत न्यूजीलैण्ड् दलयोः मध्ये क्रीड्यमानायाः प्रथमनिकषस्पर्धायाः द्वितीयदिवसस्य खेलावसानकालं यावत् न्यूजीलैण्ड् दलेन स्तोभत्रयहानि पुरस्सरम् 80+ धावनाङ्काः समर्जिताः सन्ति। एवं अद्य निकषस्पर्धायाः तृतीये दिवसे स्वस्थितिम् इतोपि दृढयितुम् एतद्दलं प्रयतेत। तावत् इतः पूर्वं प्रथमपाल्यां हि स्वीयां भारतीयदलं केवलान् 46 धावनाङ्कान् एव अर्जितुं समर्थमभवत्। निकषस्पर्धायाः प्रथमदिनं तु प्रभूतवृष्टिकारणात् प्रक्षालितमेव आसीत्, परन्तु द्वितीयदिवसे क्रीडायाः आरम्भे सति भारतस्य विल्लकाः न्यूजीलैण्ड् दलीयकन्दुकक्षेपकाणां विरुद्धं विवशाः दृष्टिं गताः। विराट कोहलीं समेत्य 5 भारतीयाः क्रीडकाः एकमपि धावनाङ्कं स्रष्टुं समर्थाः न अभवन्। वस्तुतः भारतेन अर्जिताः 46 धावनाङ्काः क्रिकेट् क्रीडायाः निकषस्पर्धासु भारतस्य तृतीयं न्यूनतमं धावनाङ्कसमर्जनमस्ति, परन्तु गृहक्रीडाङ्गणप्रदर्शनदृष्ट्या तु एतत् भारतीयदलस्य न्यूनतमं धावनाङ्कसमर्जनम् इति अवधातव्यम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।